नित्यः परमाणु अनित्यः कार्यरूपाः पुनस्त्रिविधाः शरीरेन्द्रियविषयभेदात् शरीरं वरुणलोके इन्द्रियं रसग्राहकं रसनं तच्च जिह्वाग्रवर्ती विषयः सरित्समुद्रादिः उष्णस्पर्शवत्तेजः तच्च द्विविधं नित्यमनित्यं च नित्यं परमाणुरूपम् अनित्यं कार्यरूपम् पुनस्त्रिविधं शरीरेन्द्रियभेदात् शरीरमादित्य प्रसिद्धम् इन्द्रियं रूपग्राहकं चक्षुः तच्च कृष्णताराग्रवर्ती विषय विषयश्चतुर्विधः भौमदिव्यौदर्याकरजभेदात् भौमं वह्न्यादिकम् अबिन्धनं दिव्यं विद्युदादि भुक्तस्य परिणामहेतुरौदर्यम् आकरजं सुवर्णादि रूपरहितस्पर्शवान् वायुः सद्विविधो नित्यो नित्यश्च नित्यः परमाणुरूपः अनित्यः कार्यरूपः पुनस्त्रिविधः शरीरेन्द्रियविषयभेदात् शरीरं वायुलोके इन्द्रियं स्पर्शग्राहकं त्वक् सर्वशरीरवर्ती विषय विषयवृक्षादिकम्पन हेतुः शरीरान्तः सञ्चारी वायुः प्राणः स चैकोऽप्युपाधिभेदात् प्राणापानादिसंज्ञां लभते शब्दगुणकमाकाशं तच्चैकं विभुनित्यं च अतीतादिव्यवहारहेतुः कालः स चैको विभुर्नित्यश्च अति प्राच्यादिव्यवहार हेतुर्दिक् सा चैका नित्या विभ्वीच ज्ञानाधिकरणमात्मा परमा सद्विविधः परमात्मा जीवात्मा चेति तत्रेश्वरः सर्वज्ञः परमात्मा एक एव जीवस्तु प्रतिशरीरं भिन्नो विभुर्नित्यश्च सुखाद्युपलब्धि साधनमिन्द्रियं मनः तच्च प्रत्यात्मनियतत्वादनन्तं परमाणुरूपं नित्यं च चक्षुर्मात्रग्राह्यो गुणो रूपं तच्च शुक्लनीलपीतरक्तहरितकपिशचित्रभेदात् सप्तविधं पृथिवी जलतेजो वृत्तिः तत्र पृथिव्यां सप्तविधम् अभास्वर शुक्लं जले भास्वर शुक्लं तेजसि रसनाग्राह्यो गुणो रसः स च मधुरां ललवणकटुकषायतिक्तभेदात् षड्विधः पृथिवी जलवृत्तिः तत्र पृथिव्यां षड्विधः जले मधुर एव घ्राणग्राह्यो गुणो गन्धः स च द्विविधः सुरभिरसुरभिश्च पृथिवीमात्रवृत्तिः त्वगिन्द्रियमात्रग्राह्यो गुणस्पर्शः स च त्रिविधः शीतोष्णानुष्णाशीतभेदात् पृथिव्यप्तेजवायुवृत्तिः तत्र तत्र शीतो जले उष्णस्तेजसि अनुष्णाशीतः पृथिवी वायुवोः रूपादिचतुष्टयम् पृथिव्यां पाकजमनित्यं च अन्यत्रापाकजं नित्यमनित्यं च नित्यगतं नित्यम् अनित्यगतमनित्यम् एकत्वादिव्यवहारहेतुः संख्या सा नवद्रव्यवृत्तिः एकत्वादिपरार्धपर्यन्ता एकत्वं नित्यमनित्यं च नित्यगतं नित्यम् अनित्यगतमनित्यं द्वित्वादिकं तु सर्वत्र नित्यमेव सर्वत्र नित्यमेव
मानव्यवहारासाधारणं कारणं परिमाणं नवद्रव्यवृत्तिः तच्चतुर्विधम् अणुमहद्दीर्घं ह्रस्वं चेति पृथग्व्यवहारासाधारणं पृथक्त्वम् सर्वद्रव्यवृत्तिः संयुक्तव्यवहार हेतुः संयोगः सर्वद्रव्यवृत्तिः संयोगनाशको गुणो विभागः सर्वद्रव्यवृत्तिः परापरव्यवहारासाधारणकारणे साधारणकारणे परत्वे पृथिव्यादिचतुष्टयमनोवृत्तिनि ते द्विविधे दिक्कृते कालकृते च दूरस्थे दिक्कृतं परत्वं समीपस्थे दिक्कृतमपरत्वं ज्येष्ठे कालकृतं परत्वं कनिष्ठे कालकृतमपरत्वम् आद्यपतना समवायि कारणं गुरुत्वं आद्यपतना, पृथिवी जल अद्य नहीं भगत, आद्य। आद्यपतना समवायि कारणं गुरुत्वं पृथिवी जलवृत्तिः आद्यस्यन्दना समवायि कारणं द्रवत्वं पृथिव्यप्तेजो वृत्तिः तद्विविधं सांसिद्धिकं जले नैमित्तिकं तद्विविधं सांसिद्धिकं नैमित्तिकं च सांसिद्धिकं जले नैमित्तिकं पृथिवी तेजसोः पृथिव्यां घृतादावग्निसंयोगजं द्रवत्वं तेजसी सुवर्णादौ चूर्णादिपिण्डिभावहेतुर्गुणस्नेहः जलमात्रवृत्तिः श्रोत्रग्राह्यो गुणशब्दः आकाशमात्रवृत्तिः सद्विविधो ध्वन्यात्मको वर्णात्मकश्च तत्र ध्वन्यात्मको भेर्यादौ वर्णात्मकः संस्कृतभाषादिरूपः सर्वव्यवहार हेतुर्गुणो बुद्धिर्ज्ञानं साद्विविधा स्मृतिरनुभवश्च संस्कारमात्रजन्यं ज्ञानं स्मृतिः तद्भिन्नं ज्ञानमनुभवः सद्विविधः यथार्थो यथार्थश्च तद्वति तत्प्रकारकोऽनुभवो यथार्थः यथा रजते इदं रजतम् इति ज्ञानं सैव प्रमेत्युच्यते तदभाववति तत्प्रकारकोऽनुभवो यथार्थ तदभाववति तत्प्रकारकोऽनुभवो यथार्थः यथा शुक्तौ इदं रजतम् इति ज्ञानं सैवाप्रमेत्युच्यते चतुर्विधः प्रत्यक्षानुमित्युपमिति शाब्दभेदात् तत्करणमपि चतुर्विधं प्रत्यक्षानुमानोपमानशब्दभेदात् असाधारणं कारणं करणं कार्यनियतपूर्ववृत्तिः कारणं कार्यं प्रागभावप्रतियोगी कारणं त्रिविधं समवायिनिमित्तभेदात् यत्समवेतं कार्यमुत्पद्यते तत्समवायि कारणं यथा तनत्वः पटश्च स्वगतरूपादेः कार्येण कारणेन वा सहैकस्मिन् अर्थे समवेतं सत्कारणमसमवायि कारणं यथा तन्तुसंयोगः पटस्य तन्तुरूपं पटरूपस्य
तदुभयभिन्नं कारणं निमित्तकारणं यथा तुरीवेमादिकं पटस्य तदेतत्त्रिविधकारणमध्ये यदसाधारणं कारणं तदेव करणम् तत्र प्रत्यक्षज्ञानकरणं प्रत्यक्षम् इन्द्रियार्थसन्निकर्षजन्यं ज्ञानं प्रत्यक्षम् तद्विविधं निर्विकल्पकं सविकल्पकं चेति तत्र निष्प्रकारकं ज्ञानं निर्विकल्पकं यथेदं किंचित् सप्रकारकं ज्ञानं सविकल्पकं यथादिच्छोऽयं ब्राह्मणोऽयं श्यामोऽयमिति थैंक यू गुरुजी। ओके भगत। प्रत्यक्ष ज्ञान हेतु। प्रत्यक्ष ज्ञान हेतुः प्रत्यक्ष ज्ञान हेतुः प्रत्यक्ष ज्ञान हेतुः इंद्रिया इंद्रियार्थ सन्निकर्षः। इंद्रियासन्निकर्षः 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 भगत ત્યાં થોડીક ભૂલ છે इंद्रियार्थ सन्निकर्षः આવશે। इंद्रियार्थ हम्म एक सुधारो करना को इंद्रियार्थ इंद्रियार्थ सन्निकर्षः इंद्रियार्थ सन्निकर्षः इंद्रियार्थ सन्निकर्षः ज्ञान हेतुरिंद्रिया सन्निकर्षः प्रत्यक्ष ज्ञान हेतुरिंद्रिया प्रत्यक्ष ज्ञान हेतुरिंद्रिया सन्निकर्षः प्रत्यक्ष ज्ञान हेतुरिंद्रिया सन्निकर्षः प्रत्यक्ष ज्ञान हेलो सन्निकर्ष षड्विधः। सन्निकर्षः षड्विधः सन्निकर्षः षड्विधः सन्निकर्षः षड्विधः संयोगः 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 संयुक्त समवायः। संयुक्तः समवायः हेलो जय भाई। हेलो जय भाई। समवायः नेट में जो नहीं होती मैंने जो बार पेन टाइप है आपसे। संयुक्तः समवायः संयुक्त समवायः। संयुक्त समवायः संयुक्त समवायः संयुक्त समवायः संयुक्त समवेत समवायः। संयुक्त समवेत समवायः संयुक्त समवेत समवायः संयुक्त समवेत समवायः संयोगः संयुक्त समवायः संयुक्त समवेत समवायः। संयोगः संयुक्त समवायः संयुक्त समवेत समवायः
संयोगः संयुक्तसमवायः संयुक्तसमवेतसमवायः संयोगः संयुक्तसमवायः संयुक्तसमवेतसमवायः समवायः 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 समवेतसमवायः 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 विशेषणविशेष्यभावश्चेति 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 संयोगः संयुक्तसमवायः संयुक्तसमवेतसमवायः समवायः समवेतसमवायः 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 विशेषणविशेष्यभावश्चेति चक्षुषा चक्षुषा घटप्रत्यक्षजनने चक्षुषा चक्षुषा घटप्रत्यक्षजनने चक्षुषा घटप्रत्यक्षजनने चक्षुषा घटप्रत्यक्षजनने घटप्रत्यक्षजनने संयोगः सन्निकर्षः घटप्रत्यक्षजनने संयोगः सन्निकर्षः घटप्रत्यक्षजनने संयोगः सन्निकर्षः घटप्रत्यक्षजनने संयोगः सन्निकर्षः चक्षुषा घटप्रत्यक्षजनने संयोगः सन्निकर्षः चक्षुषा घटप्रत्यक्षजनने संयोगः सन्निकर्षः गुरुजी આપણે ત્યાં સંધિ કરી શકીએ ઓલા ગ ને સ ની संयोगः सन्निकर्षः चक्षुषा घटप्रत्यक्षजनने संयोगः सन्निकर्षः चक्षुषा चक्षुषा घटप्रत्यक्षजनने संयोगः सन्निकर्षः चक्षुषा घटप्रत्यक्षजनने संयोगः सन्निकर्षः चक्षुषा घटप्रत्यक्षजनने संयोगः सन्निकर्षः घटरूपप्रत्यक्षजनने घट घटरूपप्रत्यक्षजनने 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 संयुक्तसमवायः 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 सन्निकर्षः गुरुजी તમારો અવાજ એકદમ ધીમો આવે
संयुक्त समवाय सन्निकर्षः। हेलो। हेलो। हाँ गुरुजी। हेलो। हेलो। હા ગુરુજી, તમે ઉચ્ચારણ કર્યું સંભળાણું નહીં મને. संयुक्त समवाय सन्निकर्षः। संयुक्त सम संयुक्त समवायः सन्निकर्षः. संयुक्त संयुक्त समवायः सन्निकर्षः. संयुक्त समवाय सन्निकर्षः. संयुक्त समवाय सन्निकर्षः. वो तैयारी है, सो जाएगी कदाच। नहीं हुआ इस बार का भी। इस बार तो पिछली बार से भी कम मार्क है। इतना मेहनत करके भी। 136 है, पिछली बार तो 145 था। चक्षुष संयुक्ते घटे। उतर गई हो। हेलो। हाँ भगत। चक्षुष संयुक्ते घटे। चक्षुस्संयुक्ते घटे. जी भाई। चक्षुस्संयुक्त घटे. चक्षुस्संयुक्ते घटे. चक्षु चक्षुस्संयुक्ते घटे. चक्षुस्संयुक्ते घटे. चक्षुस्संयुक्ते घटे. गुरुजी आ गए.
हेलो। चक्षुषा घट संयोगसन्निकर्षः चक्षुषा घट प्रत्यक्षितः। एक मिनट। हाँ घट रुको। रूप प्रत्यक्ष जनने संयुक्त समवाय सन्निकर्षः चक्षुः संयुक्ते घटे रूपस्य समवायात्। घट घट रूप प्रत्यक्ष जनने संयुक्त हम्म, संयुक्त समवाय सन्निकर्षः चक्षुः संयुक्ते घटे आइकॉन रूपस्य सुनो। समवाय घट हाँ घट हाँ। रूप घट हम्म, रूप प्रत्यक्ष जनने संयुक्त समवाय सन्निकर्षः चक्षुः संयुक्ते घटे रूपस्य समवायात् हाँ हाँ। घट रूप प्रत्यक्ष जनने संयुक्त समवाय सन्निकर्षः चक्षुः संयुक्ते घटे रूपस्य समवायात् घट रूप प्रत्यक्ष जनने संयुक्त समवाय सन्निकर्षः चक्षु चक्षुः संयुक्ते घटे रूपस्य समवायात् ये बटुआ उधर रहता। શું हाँ। गुरुजी? रूपत्व सामान्य प्रत्यक्षे। रूपत्व सामान्य प्रत्यक्षे रूपत्व सामान्य प्रत्यक्षे रूपत्व सामान्य प्रत्यक्षे संयुक्त समवेत समवायः। संयुक्त समवेत समवायः संयुक्त समवेत समवायः संयुक्त समवेत समवायः समवेत समवायः रूपत्व सामान्य प्रत्यक्षे संयुक्त समवेत समवायः सन्निकर्षः। रूपत्व सामान्य प्रत्यक्षे संयुक्त समवेत समवाय सन्निकर्षः रूपत्व सामान्य प्रत्यक्षे संयुक्त समवेत समवाय सन्निकर्षः रूपत्व सामान्य प्रत्यक्षे संयुक्त समवेत समवाय सन्निकर्षः चक्षुः संयुक्ते घटे। चक्षुः संयुक्ते घटे चक्षुः संयुक्ते घटे चक्षुः संयुक्ते घटे रूपं समवेतम्। रूपं समवेतं रूपं समवेतं रूपं समवेतं तत्र रूपत्वस्य। तत्र रूपत्वस्य तत्र रूपत्वस्य तत्र रूपत्वस्य रूपत्वस्य समवायात्। रूपत्वस्य समवायात् रूपत्वस्य समवायात् रूपत्वस्य समवायात् चक्षुः संयुक्ते घटे रूपं समवेतं तत्र रूपत्वस्य समवायात्। चक्षुस्संयुक्ते घटे रूपं समवेतं तत्र रूपत्वस्य समवायात् चक्षुस्संयुक्ते घटे रूपं समवेतं तत्र रूपत्वस्य समवायात् रूपत्व चक् सामान्य प्रत्यक्षे संयुक्त समवेत समवायः संयुक्त समवेत समवायः सन्निकर्षः चक्षुः संयुक्ते घटे रूपं समवेतं तत्र रूपत्वस्य समवायात्। रूपत्वसामान्य प्रत्यक्षे संयुक्तः समवेत रूपत्वसामान्य प्रत्यक्षे संयुक्त समवेत समवायः सन्निकर्षः चक्षुस्संयुक्ते घटे रूपं समवेतं तत्र रूपत्वस्य समवायात् रूपत्वसामान्य प्रत्यक्षे रूपत्वसामान्य प्रत्यक्षे संयुक्त समवेतः समवायः सन्निकर्षः
चक्षुस्संयुक्ते घटे रूपं समवेतं तत्र रूपत्वस्य समवायात् रूपत्वसामान्यप्रत्यक्षे संयुक्तसमवेतसमवायः सन्निकर्षः चक्षुस्संयुक्ते घटे रूपं सम चक्षुस्संयुक्ते घटे रूपं समवेतं तत्र रूपत्वस्य समवायात् श्रोत्रेण शब्द साक्षात्कारे श्रोत्रेण शब्द साक्षात्कारे श्रोत्रेण शब्द साक्षात्कारे श्रोत्रेण शब्द साक्षात्कारे समवायः सन्निकर्षः समवाय सन्निकर्षः समवाय सन्निकर्षः समवायः समवाय सन्निकर्षः समवाय सन्निकर्षः समवाय सन्निकर्षः समवाय सन्निकर्षः श्रोत्रेण शब्द साक्षात्कारे समवायः सन्निकर्षः श्रोत्रेण शब्द साक्षात्कारे समवाय सन्निकर्षः श्रोत्रेण शब्द साक्षात्कारे समवाय सन्निकर्षः श्रोत्रेण शब्द साक्षात्कारे समवाय सन्निकर्षः श्रोत्रेण शब्द साक्षात्कार चक्षुषा श्रोत्रेण शब्द साक्षात्कारे समवाय श्रोत्रेण शब्द साक्षात्कारे